नमो भगवते रुद्राय नमस्ते रुद्रमन्यव उत दैशवे नमः नमस्ते सुधन्वने बाहुभ्यामुत ते नमः या दैश शिवतमा शिवं बभूवते धनुः शिवाशरव्या जातवतया नो रुद्रमणया या ते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनवासन्तमया गिरिशन्ताभिजाकशीः यामिषं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रताङ्गुरमाहिकं शेः पुरुषं जगते शिवेन वचसा त्वागिरिशाच्छावदामसि यथा नः सर्वमिज्जगत यक्ष्मगुं समना असते अध्यवोचदधिवक्ता प्रथमो देव्याभिषके अहीगिश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्र अरुण उत बभ्रुः मङ्गलः ये चेमागुं रुद्राभितो दिक्षु श्रिता सहस्रशो वैशागुं हेड ईमहे असौर्यवसर्पतिनीलग्रीवाविलोहितः उदैनं गोपादृशन्नदृशन्नुदहार्यः उदैनं विश्वाभूतानि स दृष्टो मृडयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानोहन्तेभ्यो करन्नमः प्रमञ्च धन्वनस्त्वमुभयोरार्थियोर्जा याश्च देहस्तैषवः पराता भगवो वप अवतत्य धनुस्त्वकं सहस्राक्षसुते शुधे विशेर्यशल्यानां मुखा शिवो नः सुमना भव विद्यन्धनः कपर्दिनो विशल्यो बाणवागं उदा मे सन्नस्त्येषव आभुरस्य निषङ्गतिः या देहे धर्मे दृष्टमहस्ते बभूव ते धनुः तयास्मान् विश्वतस्तमयक्ष्मया परिध्वजा नमस्ते अस्त्वाजुधायानाददाज धृष्णवे उभाभ्यामुत ते नमो बाहुभ्यां तव धन्वने परिदे धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अतो यैषधिस्तवारे अस्मन्निदेहितम् नमो हिरण्यबाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय द्विषीमते पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीधिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये नमो नमो रुद्राय च दाविने नां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहिताय पतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भवन्तये वारिवस्कृताय औषधि नमो नमः उच्चैर्घोषाय क्रन्दयते पत्नीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमानायनं व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निषधिमते तस्कराणां पतये नमो नमो वंसते परिवंसते स्तायूनां पतये नमो नमो निचैरवे परिचरायारण्यानां पतये नमो नमो भ्योजिकागं सद्भ्योमुष्णदां पतये नमो नमो सिमभ्यो नक्तञ्जरभ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलञ्चानां पतये नमो नमः ईशमभ्यो धन्वाभिभ्यश्च वो नमो नमः आदन्वानेभ्यः प्रचतदानेभ्यश्च नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यद्भ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वभभ्यो जाग्रभ्यश्च वो नमो नमः स्तुष्टभ्यो दावभ्यश्च वो नमो नमः सभाभ्यश्च नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिगं हरेभ्यश्च वो गृच्छेभ्यो गृच्छपदेभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपदेभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपदेभ्यश्च नमः सेनाभ्यश्च सेनानिभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहेतृभ्यश्च वो नमो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निजादेभ्यश्च नमः ईशकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमः मृगयुभ्यश्वनिभ्यश्च वो नमो नमः स्वभ्यश्वपदेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रुतिकण्ठाय च नमः कवर्दिने च व्यप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने
जनाने जनमा गिरिशाय च शिपिविष्टाय जनमा मेरुट्टमाय च सुमते जनमा च वामनाय जनमा बृहते च वर्षेयसे जनमा वृद्धाय च संवृद्धये जनमा अग्र्याय च प्रथमाय जनमा आशवे च चिराय जनमा शीघ्राय च शेभ्याय जनमा ऊर्म्याय च वस्वन्याय जनमा स्रोतस्याय च दीप्याय च ज्येष्ठाय च कनिष्ठाय जनमा पूर्वजाय च परजाय जनमा मध्यमाय च अपगल्भाय जनमा च कन्याय च बुद्ध्याय जनमा सोभ्याय च प्रतिसर्याय जनमा याम्याय च क्षेम्याय जनमा उर्व्याय च नवसान्याय जनमा वन्याय च कक्ष्याय जनमा श्रवाय च प्रतिश्रवाय जनमा आशुषेनाय च आशुरथाय जनमा शूराय च अपभिन्दते जनमा वर्मिने च वरोधिने जनमा बिल्मिने च कवचने च श्रुतसेनाय च नमो दन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो दोताय च प्रहिताय च नमो निषङ्गिने च शुतिमते च नमस्तीक्ष्णे च वेजायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रद्धाय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोद्याय च नमो नाद्याय च वैशन्ताय च नमः कोप्याय च वट्याय च नमो वृष्याय च नमो मेघ्याय च विद्युद्याय च नमः ईघ्र्याय च दप्याय च नमो वात्याय च रेत्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रे वधाय च दूरे वधाय च नमः हन्त्रे च हनीयते च नमः वृक्षेभ्यो हरिकेशेभ्यो च नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तीर्थ्याय च कोल्याय च नमः वार्याय च नमः प्रतरणाय च उत्तरणाय च नमः आचार्याय च लाद्याय च नमः षष्ठाय च भेन्याय च नमः सिकत्याय च प्रभाक्याय च प्रबध्याय च नमः किगंशिलाय च क्षयनाय च नमः कवर्दिने च पुलस्तये च नमः गोष्ठ्याय च गृह्याय च नमः स्तल्प्याय च गेह्याय च नमः कार्याय च कक्वरेष्ठाय च नमः आकृतय्याय च निवेश्याय च नमः पागं संज्ञाय च रजस्याय च नमः शुष्काय च हरित्याय च नमः लोप्याय च नमः ऊर्म्याय च सौर्म्याय च नमः पन्याय च वर्णशद्याय च नमः अपगुरमानाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः वक्किरिकेभ्यो देवानागमृतकेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनर्हतेभ्यो नमः आमीवत्केभ्यः प्रापयन्धतत्पदे दरिद्रन्नीलोहित येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममते जाते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी दया नो मृडजीवसे मागं रुद्राय दवसे कवर्दिने क्षेद्वीराय प्रभरामहे मतिम् यथा न शमसद्विपदे चतुष्पदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनोमयस्कृते क्षयद्वीराय नमसा विधेमते यच्छञ्जयास्तमुनुराय जय पिता ततस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानोद्भगं मानवुक्षन्तमुतमानवुक्षितम् मानवधेपितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोकेतन ये मान आयुषिमानो गोषमानो अश्वेषुरीरिषः रुद्रभामितोऽवधेर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उदपोरुशक्ने क्षयद्वीराय नमस्मे ते अस्तु रक्षाजनाधिज देव ब्रोह्यधा जनः शर्म यच्छद्विवरहाः स्तुहि श्रुतङ्गर्तसदञ्जीवानं मृगन्न भीममुपहत्नुमुग्रम् मृडाजरिद्रे रुद्रस्तवानान्यन्दे त्वन्निव पन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तपरित्वेषस्य दुर्मतिरघायोः अवस्थिरामकवध्यस्तनश्वमेढस्तोगायतनयाय मृडय मे दृष्टमशिवतमशिवानः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचरपिनाकं बिभ्रदाकहि विकिरतविलदोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं हेतयोऽन्यमस्मन्निपपन्तुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृते सहस्राणि सहस्रशो ये रुद्राधिभूम्याम् येषाकं सहस्रयोजने वधन्वानि तन्वसे अस्मिन् महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्चिकण्ठाश्च क्षमाजराः नीलग्रीवाश्चिकण्ठादिवकं रुद्रा उपश्रुताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पथाम्बतिरक्षय ऐलभृतायव्युधः ये तीर्थानि प्रचरन्ति शृगावन्तो निषङ्गिनः ये एतावन्तश्च भूयाकंसश्च दिशो रुद्राविदस्थिरे
तेषाकं सहस्रयोजने वधन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्या येऽन्तरिक्षे ये दिवि येषामन्नं वादावर्षमिषवस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते न ते यन्विष्मायश्च नोद्वेष्टितं भोजं मे ददामि ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्तेऽस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्मा शिवो